बाह्यं स्पर्शान् कृत्वा बहिर्बाह्यं चक्षुश्चैवान्तरे भ्रुवः प्राणापानौ समकृत्वा नासाभ्यन्तरचारिणौ योतेन्द्रियो मनोबुद्धि मुनिर्मोक्षपरायणः विगतेश्च भयक्रोधो यो सदा मुक्त एव सः भोक्तारं योगतपसां सर्वलोको महेश्वरं सुहृदं सर्वभूतानां गात्वा मां शान्तिमिच्छति ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्री कृष्णार्जुन संवादे कर्म संन्यास योग नाम पंचमोऽध्यायः अथ गीता महात्म्यम् श्री भगवानुवाच गीताश्रये अहं तिष्ठामि गीता मे परमं गृहम् गीता ज्ञानं समाश्रित्य त्रिलोकीं पालयामि अहम् सर्वेषां मङ्गलं भूयात् सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु